श्रीगुरुभ्यो नमः। हरिः ॐ। गणानां त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणस्पत नः शृण्वन्नोतिभिः सीदसादनम् अग्निमीळे पुरोहितं यज्ञस्य देवमृत्विजम् होतारं रत्नधातमम् ईशेत्वोर्जेत्वा वायवस्तोपायवस्तदेवो वः सविता प्रार्पयतु श्रेष्ठतमाय कर्मण आप्यायत्वमग्निया देवभागमूर्जस्वती पयस्वती प्रजापतिरनमीव अयक्ष्मामावस्थेन ईशतमाकशकुंसो रुद्रस्य हेतिः परिवो वृणत्तु ध्रुवा अस्मिन् गोपतो स्यात भक्तिर्यजमानस्य पशून् पाहि अग्न आयाहि भीतये गृहाणो हव्यदातये निहोता सत्सि बर्हिषि शन्नो देवीरभिष्ठय आपो भवन्तु पीतये शय्योरभिस्रवन्तु नः कृणुष्व पाजप्रसिद्धिं न पृथ्वीं यायि राजे वामभागुम् इभेन तृष्वेमनुप्रसिद्धिं द्रोणानोस्तासि विद्य रक्षसस्तपिष्ठैः तव भ्रमास आशुया पतन्त्यनुस्पृशदृशताशोषुचानः तपोगश्यग्ने जुह्वा पतङ्गान सन्दितो विसृज विश्वगुल्काः प्रतिस्पशो विसृजतोर्डितमो भवापायुर्विशो अस्या अदग्धः यो नो दूरे अधशकुंसो यो अन्त्यग्ने माकिष्टे व्यथिराधदर्शीत् उदग्ने तिष्ठ प्रत्यातनुष्वन्यमित्रागुम् ओषतात्तिग्महेते यो न अरातिकुं समिधान चक्रे नीचातं धक्षत सन्न शुष्कम् ऊर्ध्वो भव प्रतिविद्याद्यस्मदाविष्कृणुष्व दैव्यान्यग्ने अवस्थिरा तनुहि यातु जूनां जामिमजामिं प्रमृणीः शत्रून् स ते जानाति सुमतिं यविष्ठयैमथे ब्रह्मणे घातुमैरत विश्वान्यस्मे सुदिनानि रायोद्युम्नान्यर्यो विदुरो अभिद्यौत सेदग्ने अस्तु सुभगः सुदानुर्यस्त्वानित्येन हविषाय भुक्तैः पिप्रेषति स्व आयुषि दुरोणे विश्वे तस्मै सुदिना सा सदिष्टिः अर्चामिते सुमतिं घोः शर्वाक्सन्ते भावाता जरता वियङ्गीः स्वश्वा सुरथा मज्जये भास्मे क्षत्राणि धारयेरनुद्योन् इह त्वा भूर्याचरेदु पद्मन्दोषावस्तर्दीधिवागुं समनुद्योन् क्रीडन्तस्त्वा सुमनसः सपे भाभिद्युम्नातश्चिवागुं सोजनानाम्
यस्त्वा स्वस्वस्सु हिरण्यो अग्न उपयाति वसुमता रथेन तस्य त्राता भवसि तस्य सखायस्थ आतिथ्यमानुषग्जुजोषत महोरुजामि बन्धुता वचोभिस्तन्मा पितुर्गोतमादन्वियाय त्वन्नो अस्य वचसश्चिकिद्धिहोतर्यविट्टसुक्रतोदमूनाः अस्वप्नजस्तरणयः सुषेभा अतन्द्रासो भृका अश्रमिष्ठाः ते पायवः सद्यञ्चो निषद्याग्ने तव नः पान्त्वमूर ये पायवो वामते यन्ते अग्ने पश्यन्तो अन्धं दुरितादरक्षन् ररक्षता सुकृतो विश्ववेदादिप्सन्त इद्रिपवोदाह देवुः त्वया वयगुं सधन्यस्तोतास्तव प्रणीत्यश्यामवाजान उभासगुं सासूदय सत्यता ते नुष्टुया ऋणह्यक्रयाण अयाते अग्ने समिधा विदेव प्रतिस्तोमगुं शस्यमानं गृभाय दहाशसो रक्षसः पाह्यस्माद्रुह निदो मित्रमहो अवद्यात् रक्षोहणं वाजिनमाजिघर्मि मित्रं प्रतिष्ठमुपयामि शर्म शिशानो अग्निक्रतुभिः समिद्धः सनोति वासहिषः पातु नक्तम् विज्योतिषा बृहता भात्यग्निराविर्विश्वानि कृणुते महित्वा प्रादेवीर्भायाः सहते दुरे वाशिषीते शृङ्गे रक्षसे विनिक्षे उत स्वानासोऽभिविशन्त्वग्ने स्तिग्मायुधा रक्षसे हन्तवावु इन्द्रं वो विश्वतस्परिहवामहे जनेभ्यः अस्माकमस्तु केवलः इन्द्रन्नरो देवधिताः वन्ते यत्पार्यायुनजते धियस्ताः शूरो नृशाता शवसश्च कान आगोमतिव्रजे भजात्वन्नः इन्द्रियाणि शतक्रतो याते जनेषु पञ्चसु इन्द्रतानि त आवृणे अनुते दायिमः इन्द्रियाय सत्राते विश्वमनुवृत्रहत्ते अनक्षत्रमनुसहो यजत्रेन्द्रदेवेभिरनुते नृशक्ये आयस्मिन् सप्तव सभास्तिष्ठन्ति स्वारुहो यथा ऋषिरः दीर्घश्रत्तम इन्द्रस्य घर्मो अतिथिः आमासु पक्वमैरय आसूर्यकुम्रोहयो दिवि घर्मन्न सामन्तपतासु वृत्तिभिर्जुष्टं गिर्वणसे गिरः इन्द्रमिद्गाथिनो बृहदिन्द्रभर्गेभिरर्किणः इन्द्रं वाणीरनोषत गायन्ति त्वा गायत्रिणोऽर्चन्त्यर्कभर्गिणः ब्रह्माणस्त्वा शतक्रतवुद्वगुंशविभजेमिरे अगुम्भो मुचे प्रभरे मामनीषामोचिष्टदाम्ने सुमतिं गृहाणाः इदमिन्द्रप्रतिहव्यं गृहाय सत्याः सन्तु यजमानस्य कामाः विवेशयन्माधिषणा जजानस्तवे पुरा पार्यादिन्द्रमन्नः अगुम्भसो यत्र पीपरद्यतानो नावे गयान्तमुपये हवन्ते
प्रसम्राजं प्रथममध्वराणामगुम्भोमुचं वृषभं यज्ञियानाम् अपान्नपातमश्विनाहयन्तमस्मिन्नर इन्द्रियं धत्तमोजः विन इन्द्रमृधो जहि नीचायच्छ मृतन्यतः अधस्पदं तमीं कृधयो अस्माकम् अभिधासति इन्द्रक्षत्रमभिभाममोजो जायथा वृषभचर्षणीनाम् अपानुगोचरममित्रयन्त मुरुं देवेभ्यो अकृणोरुलोकम् मृगो न भीमः कुचरो गिरिष्ठाः परावत आजगामा परस्याः श्रुतगं सगुंशाय पविविन्द्रदिग्बं विशत्रून्तानि विवृधोऽनुदस्व विशत्रून् विवृधोऽनुद विवृत्रस्य हनूरुज विमन्युमिन्द्रभामितो मित्रस्याभिदासतः त्रातारमिन्द्रमवितारमिन्द्रगुं हवे हवे सुहवगुं शोरमिन्द्रम् भुवेन शक्रं पुरुहूतमिन्द्रगस्वस्तिनो मघवधात्विन्द्रः माते अस्यागं सहसा वन्परिष्टा वघाय भूमहरिवः परादै त्रायस्वनो वृकेभिर्वरोधैस्तव प्रियासः सूरिषु स्याम अनवस्थे रथमश्वाय तक्षन्त्वष्टा वज्रं पुरुहूतद्युमन्तम् ब्रह्माण इन्द्रं महयन्तो अर्कैरवर्धयन्नहये हन्तबाबु वृष्णे यत्ते वृषणो अर्कमध्यानिन्द्रग्रावाणो अदितिः सजोषाः अधश्वासो ये पवयो रथा इन्द्रेषिता अभ्यवर्तन्त दस्यून यत इन्द्रभयामहे ततो नो अभयं कृधि मघवञ्चग्धितवतन्न ऊतये विद्विषो विवृधो जहि स्वस्तिदा विशस्पतिर्वृत्रः विवृधो वशी वृषेन्द्रः पुरयेतु न स्वस्तिदा अभयङ्करः महागुम् इन्द्रो वज्रबाहुः षोडशी शर्म यच्छतु स्वस्ति नो भगवा करोतु हन्तु पाप्मानयोऽस्मान् द्वेष्टि सजोषा इन्द्रसगणो वरुद्भिः सोमं पिब वृत्रहञ्छूरविद्वान् जहि शत्रुगं रपवृधो नुधस्वाथाभयं कृणुहि विश्वतो नः ये देवाः पुरः सदोऽग्निनेत्रा रक्षोहनस्तेन पान्तु तेनो बन्तु तेभ्यो नमस्तेभ्यः स्वाहा ये देवा दक्षिणसदो यमनेत्रा रक्षोहनस्तेन पान्तु तेनो बन्तु तेभ्यो नमस्तेभ्यः स्वाहा ये देवा पश्चात् सदः सवितुनेत्रा रक्षोहनस्तेन त्वतेन त्वतेभ्यो नमस्तेभ्यः स्वाहा ये देवा उत्तरसदो वरुणनेत्रा रक्षोहनस्तेन त्वतेन त्वतेभ्यो नमस्तेभ्यः स्वाहा ये देवा उपरिषदो बृहस्पतिनेत्रा रक्षोहनस्तेन त्वतेनो बन्तु तेभ्यो नमस्तेभ्यः स्वाहाग्नये रक्षोऽग्ने स्वाहा यमाय रक्षोऽग्ने स्वाहा सवित्रे रक्षोऽग्ने स्वाहा वरुणाय रक्षोऽग्ने स्वाहा बृहस्पतये द्वस्वदे रक्षोऽग्ने स्वाहा अग्निरायुष्मान् स वनस्पतिभिरायुष्मान् तेन त्वायुषायुष्मन्तं करोमि सोम आयुष्मान् समोषधिभिरायुष्मान्
तेन त्वायुषायुष्मन्तं करोमि यज्ञ आयुष्मान् स दक्षिणाभिरायुष्मान् तेन त्वायुषायुष्मन्तं करोमि ब्रह्मायुष्मत्तद्ब्राह्मणेरायुष्मन्तेन त्वायुषायुष्मन्तं करोमि देवा आयुष्मन्तस्ते मृतेनायुष्मन्तस्तेन त्वायुषायुष्मन्तं करोमि यावामिन्द्रावरुणाय तव्यातनोस्तये मम गुम्भसो मुञ्चतं यावामिन्द्रावरुणा सहस्यातनोस्तये मम गुम्भसो मुञ्चतं यावामिन्द्रावरुणा रक्षस्यातनोस्तये मम गुम्भसो मुञ्चतं यावामिन्द्रावरुणा तेजस्यातनोस्तये मम गुम्भसो मुञ्चतम् यो वामिन्द्रावरुणा भग्नोऽस्रामस्तं वामेतेनावयजे यो वामिन्द्रावरुणा दिवात्स्वपशुस्रामस्तं वामेतेनावयजे यो वामिन्द्रावरुणा चतुष्पात्स्वस्रामस्तं वामेतेनावयजे यो वामिन्द्रावरुणा गोष्ठे स्रामस्तं वामेतेनावयजे यो वामिन्द्रावरुणा गृहेषु स्रामस्तं वामेतेनावयजे यो वामिन्द्रावरुणाप्सुस्रामस्तं वामेतेनावयजे यो वामिन्द्रावरुणौषधीषु स्रामस्तं वामेतेनावयजे यो वामिन्द्रावरुणा वनस्पतिषु स्रामस्तं वामेतेनावयजे अग्ने यशस्विन् यशसे मम पर्येन्द्रावते मपचितिर्विहावः अयं मूर्धा परमेष्टि सुवच्चाः समानानामुत्तमश्लोको अस्तु भद्रं पश्यन्त उपसेतुरग्रे तपो दीक्षा मृषयः स्ववर्विदः ततः क्षत्रं बलभोजश्च जातं तदस्मै देवा अभिसन्नवन्तु धाता विधाता परमोतसन्द्र प्रजापतिः परमेष्ठी विराजा स्तोभाश्चन्दाकुंसि विविधोम आहुरे तस्मै राष्ट्रमभिसन्नवाम अभ्यावर्तध्वमुपमेतसाकमयगुं शास्ताधिपतिर्वो अस्तु अस्य विज्ञानमनुसगुं रभध्वमिमं पश्चादनुजीवाथ सर्वे ऋताशार्धृतधामाग्निर्गन्धर्वः स इदं ब्रह्मक्षत्रं पातु तस्मै स्वाहा तस्योषधयोऽप्सरस ऊर्जो नामता इदं ब्रह्मक्षत्रं पान्तु ताभ्यः स्वाहा सगुंहितो विश्वसामा सूर्यो गन्धर्वः स इदं ब्रह्मक्षत्रं पातु तस्मै स्वाहा तस्य मरीचयो सरस आयुभो नामत इदं ब्रह्मक्षत्रं पान्तु ताभ्यः स्वाहा सुषुम्नः सूर्यरश्मिश्चन्द्रमा गन्धर्वः स इदं ब्रह्मक्षत्रं पातु तस्मै स्वाहा तस्य नक्षत्राण्यप्सरसो भेकुरयो नामत इदं ब्रह्मक्षत्रं पान्तु ताभ्यः स्वाहा भुज्युस्वपर्णो यज्ञो गन्धर्वः स इदं ब्रह्मक्षत्रं पातु तस्मै स्वाहा तस्य दक्षिणा अप्सरसस्तवा नामत इदं ब्रह्मक्षत्रं पान्तु ताभ्यः स्वाहा प्रजापतिर्विश्वकर्मा मनो गन्धर्वः स इदं ब्रह्मक्षत्रं पातु तस्मै स्वाहा तस्य सामान्यप्सरसो वह्नयो नामत इदं ब्रह्मक्षत्रं पान्तु ताभ्यः स्वाहे शिरो विश्वव्यजावातो गन्धर्वः स इदं ब्रह्मक्षत्रं पातु तस्मै स्वाहा तस्यापोऽप्सरसो भूता नामत इदं ब्रह्मक्षत्रं पान्तु ताभ्यः स्वाहा भुवनस्य पते यस्य त उपरि ग्रहा इह च
स नो रास्वाच्चानिगुं रायस्पोषकं सुवीर्यगं संवत्सरेणागस्वस्तिग्स्वाहा परमेष्ट्यधिपतिर्मृत्युर्गन्धर्वः स इदं ब्रह्मक्षत्रं पातु तस्मै स्वाहा तस्य विश्वमप्सरसो भुवो नामत इदं ब्रह्मक्षत्रं पान्त्वताभ्यः स्वाहा स्वक्षितिः स्वभूतिर्भद्रकृत् स्ववर्वान् पर्जन्यो गन्धर्वः स इदं ब्रह्मक्षत्रं पातु तस्मै स्वाहा तस्य विद्युतोऽप्सरसो रुचो नामत इदं ब्रह्मक्षत्रं पान्त्वताभ्यः स्वाहा दूरे हेतिरमृडयो मृत्युर्गन्धर्वः स इदं ब्रह्मक्षत्रं पातु तस्मै स्वाहा तस्य प्रजा अप्सरसो भीरुवो नामत इदं ब्रह्मक्षत्रं पातु ताभ्यः स्वाहा चारुकृपणकाशीकामो गन्धर्वः स इदं ब्रह्मक्षत्रं पातु तस्मै स्वाहा तस्यादयोऽप्सरसः शोचयन्तीर्नामत इदं ब्रह्मक्षत्रं पातु ताभ्यः स्वाहा स नो भुवनस्य पते यस्य त उपरि ग्रह इह च वरब्रह्मणेऽस्मै क्षत्राय महि शर्म यच्छ स्वाहा नमो अस्तु सर्पेभ्यो ये के च पृथिवीमनु ये अन्तरिक्षे ये दिवि तेभ्यः सर्पेभ्यो नमः ये दोरोचने दिवो ये वा सूर्यस्य रश्मिषु येषामप्सु सदकृता तेभ्यः सर्पेभ्यो नमः या इषवो यातु धानानां ये वा वनस्पतिगम्रनु ये वा वटेषु शेरते तेभ्यः सर्पेभ्यो नमः अयं पुरो हरिकेशः सूर्यरश्मिस्तस्य रथकृत्सस्य रथौजाश्च सेनानिग्रामण्यो पुञ्जिकस्थला च कृतस्थला चाप्सरसो यातु तानाहेति रक्षागुंसि प्रहेतिस्तेभ्यो नमस्ते नो मृडयन्तु तेयं विश्वायश्च नो द्वेष्टितं भोजं भेददाभ्रजं दक्षिणा विश्वकर्मा तस्य रथस्वरश्च रथे चित्रश्च सेनानिग्रामण्यो मेढका च सहजन्या चाप्सरसो दंष्णवः पशवो हेतिः पौरुषेयो वधप्रहेतिस्तेभ्यो नमस्ते नो मृडयन्तु तेयं विस्मयश्च न द्वेष्टितं भोजं भेदधाम्ययं पश्चात् विश्वव्यचास्तस्य रथप्रोतश्च समरतश्च सेनानिग्रामण्यो प्रम्लोचन्ति चारुं लोचन्ति चाप्सरसो सर्पाहेतिर्व्याघ्रा प्रहेतिस्तेभ्यो नमस्ते नो मृडयन्तु तेयं विस्मयश्च न द्वेष्टितं भोजं भेददाम्ययमुत्तरात् संयद्वसुस्तस्य सेनजिच्च सुषेणश्च सेनानिग्रामण्यो विश्वाची च घृताचीताप्सरसा वापो हेतिर्वातप्रहेतिस्तेभ्यो नमस्ते नो मृडयन्तु तेयं विस्मयश्च नो द्वेष्टितं भोजं भेददाम्ययमुपर्यवाग्वसुस्तस्य ताच्यश्चारिष्टनेमिश्च सेनानिग्रामण्या पूर्वशी च पूर्वचित्तिश्चाप्सरसो विद्युद्भीतिरवस्फूर्जन् प्रहेतिस्तेभ्यो नमस्ते नो मृडयन्तु तेयं विस्मयश्च नो द्वेष्टितं भोजं भेददामि आशुशिशानो वृषभो न युग्मो घनाघनः क्षोभनश्चर्षणीनाम् संकन्दनो निमिष एकवीरः शतकं सेना अजयत् साकमिन्द्रः संकन्दनेनानिमिषेण जिष्णुना युत्कारेण दुष्टवनेन धृष्णुना
तदिन्द्रेण जयत तत्सहध्वं युधो नर इषु हस्तेन पृष्ठा स इषु हस्ते स निषङ्गिभिर्वशी सर्गस्रष्टा स युध इन्द्रो गणेन सर्वं सुष्टजित्सोमपाबाहु सद्भ्योर्ध्वधन्वागृहीताभिरस्ता बृहस्पते परिदीया रथेन रक्षोहामित्रागम् अपबाधमानः प्रभञ्जन् सेना प्रभृणो युधा जयन्नस्माकमेध्यभिता रथानाम् गोत्रविदं गोविदं वज्रबाहुं जयन्तमद्मप्रभणं तमोजसा इमगं सजाता अनुरीरयध्वमिन्द्रगं सखायोरुसगं प्रभध्वम् बलविज्ञायस्तविरप्रवीरः सहस्वान् वाजी सहमान उग्रः अभिवीरो अभिसत्त्वा सहोदा चैत्रमिन्द्ररथमादिष्ट गोवित अभिगोत्राणि सहसा गाहमानो धायो वीरः शतमन्युरिन्द्रः दुश्चवनप्रदनाषाढयुध्योऽस्माकं सेना अवतु प्रयुत्सु इन्द्र आसाग्नेता बृहस्पतिर्दक्षिणा यज्ञः पुरयेतु सोमः देवसेनानामभिभञ्जतीनां जयन्तीनां मरुतो यन्त्वग्रे इन्द्रस्य विष्णो वरुणस्य राज्ञ आदित्यानां मरुतागं शब्द उग्रम् महामनसां भुवनच्चवानां घोषो देवानां जयतामुदस्थात् अस्माकमिन्द्रसवृतेषु ध्वजेष्वस्माकं या इषवस्ता जयन्तु अस्माकं वीरामुत्तरे भवन्त्वस्मानुदेवा अवताहवेषु उद्धर्शय भगवन्नायुधान्युत्सत्त्वनां मामकानां महागुंसि पुत्रत्रहन् वाजिनां वाजिनान्युद्रथानां जयतामेतु घोषः उपप्रेत जयता नरस्थिरावः सन्तु बाहवः इन्द्रो वः शर्म यच्छत्वना दृश्यायता सत अवसृष्टा परापतशरभ्ये ब्रह्मसगंशिता गच्छामित्रां प्रविशमैषां कञ्चनोच्छिषः मर्माणि ते वर्मभिश्चादयामि सोमत्वा राजामृतेनाभिवस्ताम् उरोर्वरीयो वरिवस्ते अस्तु जयन्तं त्वामनुमदन्तु देवाः यत्र बाणाः सम्पतन्ति कुमाराभिशिखा इव इन्द्रो हस्तत्र वृत्रः विश्वाः शर्म यच्छतु शञ्च मे वयश्च मे प्रियञ्च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भद्रञ्च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणञ्च मे यन्ता च मे धत्ता च मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे महश्च मे संविच्च मे ज्ञात्रञ्च मे सूश्च मे प्रसूश्च मे सीरञ्च मे नयश्च भरतञ्च मे व्रतञ्च मे यक्ष्म च मे नामयश्च मे जीवातुश्च मे दीर्घायुत्तञ्च मे नमित्रा च मे भयञ्च मे सुखञ्च मे शयनञ्च मे सूषा च मे सुदिनञ्च मे ममाग्ने वर्चो विहवेश्वस्तु भयं त्वे धानास्तनुवं पुषेम मह्यं नमन्ता प्रतिशश्चतस्रत्वयाध्यक्षेण पृतनादयेम मम देवा विहवे सन्तु सर्व इन्द्रावन्तो मरुतो विष्णुरग्निः ममान्तरिक्षमुरुभोपमस्तु मह्यं वातः पवतां कामे अस्मिन् मयि देवाद्रविणमायजन्तां मय्याशीरस्तु मयि देवहूतिः
दैव्याहोतारावविशन्त पूर्वे रिक्तास्याम तनुमासु वीराः मह्यं यजन्तु मम यानि हव्यापूतिः सत्या मनसो मे अस्तु येनो मानिगां कथमच्चराहं विश्वे देवासो अधिवोचतामि देवी षडुर्वीरुणक्लुणोत विश्वे देवास इह वीरयध्वम् माहास्महि प्रजया मातनुर्भिर्मारधामद्विषते सोमराजन् अग्निर्मन्युन् प्रतिनुदन् पुरस्ताददब्धो गोपाः परिपाहिनस्त्वम् प्रत्यञ्चोयन्तो निगुधः पुनस्ते मैषां चित्तं प्रबुधा विनेशत धाता धातॄणां भुवनस्य यस्पतिर्देवगं सवितारमभिमातिशाहम् इमं यज्ञमश्विनो वा बृहस्पतिर्देवाः पान्तु यजमानन्यर्थात् उरुव्यचानो महिषः शर्मयगुं सदस्मिन् हवे पुरुहूतः पुरुक्षु स न प्रजायै हर्यश्वमृडयेन्द्रमानो रीरिषो मा परादाः येनः सपत्ना अपते भवन्तीन्द्राग्निभ्यामवबाधामहेतान् वसवो रुद्रा आदित्या उपरि स्पृशा भोग्रं चेत्तारमधिराजमक्रन् अर्वाञ्चमिन्द्रममुतो हवामहे यो गोदिद्धनजिदश्वधिद्यः इमं नो यज्ञं विहवेजुषस्वास्य कुर्वो हरिवो मेदिनन्त्वा अग्नेर्मन्वे प्रथमस्य प्रचेतसोऽयं पाञ्चजन्यं बहवः समिन्धते विश्वस्यां विशिप्रविशिवागुं समीमहे स नो मुञ्चत्वगुंहसः यस्येदं प्राणन्निविशद्यते दधि यस्य जातं जनमानं च केवलम् स्तोम्यग्निं नाधितोतो हवीमि स नो मुञ्चत्वगुंहसः इन्द्रस्य मन्ये प्रथमस्य प्रचेतसो वृत्रग्नस्तोमा उपमामुपागुः यो धाशुषः सुकृतो हवमुपगन्ता स नो मुञ्चत्वगुंहसः यः सङ्ग्रामं नयति संवशी युधेयः पुष्टानि सगं सृजति त्रयाणि स्तोमीन्द्रन्नातितोजो हवीमि स नो मुञ्चत्वगुंहसः मन्वे वान्वित्रा वरुणा तस्य वित्तगुं सत्योजसा द्रुगुंहणायं नुदेथे या राजानगुं सरतं यात उग्रातानो मुञ्चतमागसः यो वागुं रथरुजुरश्मिः सत्यधर्मामितुश्चरन्तमुपयाति दूषयन् स्तोमिभित्रा वरुणानातितोतो हवीमितो नो मुञ्चतमागसः वायोः सवितुर्विदधानि मन्महे यावात्मन्मद्विभृतो यौ च रक्षतः यो विश्वस्य परिवो बभूवुतस्तौ नो मुञ्चतमागसः उपश्रेष्टान आशिषो देवयोर्धर्मे अस्थिरन् स्तोमि वायुगुं सवितारं नातितोजो हवीमितो नो मुञ्चतमागसः रथितमो रथीनामक्व ऊतये शुभं गविट्टो सुयमेभिरश्वैः ययोर्वां देवो देवेष्वनिशितमोजस्तौ नो मुञ्चतमागसः यदयादं वहतगुं सूर्यायास्त्रिचक्रेण सगुं सदभिच्यमानौ स्तोमि देवावश्विनो नातितोजो हवीमितो नो मुञ्चतमागसः मरुतां मन्वे अधिनो ब्रुवन्तु प्रेमां वाचं विश्वामवन्तु विश्वे
आशोर्भुवे सुयमानूतयेतेनो मुञ्चत्वेन सह तिक्पमायुधा वीडितगुं सहस्वद्दिव्यगणशर्धप्रतनासु जिष्णु स्तौमि देवान् मरुतो नातितो जोहवीमितेनो मुञ्चत्वेन सह देवानां मन्वे अधिनो ब्रुवन्तु प्रेमां वाचं विश्वामवतु विश्वे आशोर्भुवे सुयमानूतयेतेनो मुञ्चत्वेन सह यदिदं मा विशोचति पौरुषेयेन दैव्येन स्तौमि विश्वान् देवान्नादितो जोहवीमितेनो मुञ्चत्वेन सह अनुधोद्यानुमतिर्यज्ञं देवेषु मन्यताम् अग्निश्च हव्यवाहनो भवतां दाशु सेमयः अन्वितनुमते त्वं मन्यासेशं च नकृधि क्रत्वे दक्षायनो हि नु प्रण आयो पुंसितारिषः वैश्वानरो न ऊत्या प्रयातु परावतः अग्निरुक्थेन वाहसा पृष्टो दिवि पृष्टो अग्निपृथिव्यां पृष्टो विश्वावोषधीराविवेश वैश्वानरः सहसा पृष्टो अग्निः स नो दिवासनिशः पातु नक्तम् ये अप्रतेताममिते विरोजोभिर्ये प्रतिष्ठे अभवतां वसूनाम् स्तौमिद्या वा पृथिवीनादितो जोहवीमितेनो मुञ्चतमगं हसः उर्वीरोदसी परिवक्रोतं क्षेत्रस्य पत्नी अधिनो ब्रूयातम् स्तौमिद्या वा पृथिवीनादितो जोहवीमितेनो मुञ्चतमगं हसः यत्ते वयं पुरुषत्राय विष्टानि विद्वागुं सच्चक्रमाकच्चनागः कृधे स्वस्माकम् अधिधेरनागाव्येनागं सिजिष्टतो विश्वगग्ने यथा हतत्वसवो गौर्यं चित्पदिशिताममुञ्चताय जत्राः येवात्वमस्मत्प्रमुञ्चाव्यगुम्भ प्रातार्यग्ने प्रतरान्न आयुः समीचीनामासि प्राचीदित्तस्यास्तेऽग्निरधिपतिरसितो रक्षितायश्चाधिपतिर्यश्च गोप्ताताभ्यां नमस्तौ नो मृडयतां देयं भीष्मो यश्च नोद्वेष्टितं वाञ्जं वेददाम्योजस्विनीनामासि दक्षिणादित्तस्यास्त इन्द्रोऽधिपतिप्रदापूरक्षितायश्चाधिपतिर्यश्च गोप्ताताभ्यां नमस्तौ नो मृडयतां तेयं भीष्मो यश्च नोद्वेष्टितं वाञ्जं भेददामि प्राचीनामासि प्रतीचीदित्तस्यास्ते सोमोऽधिपतिस्वजो रक्षितायश्चाधिपतिर्यश्च गोप्ताताभ्यां नमस्तौ नो मृडयतां तेयं भीष्मो यश्च नोद्वेष्टितं वाञ्जं मे ददाम्यभस्तावानाभास्युदीचीदित्तस्यास्ते वरुणाधिपतिस्थिरश्चरादिरक्षित यश्चाधिपतिर्यश्च गोप्ताताभ्यां नमस्तौ नो मृडयतां तेयं भीष्मो यश्च नोद्वेष्टितं वाञ्जं मे ददाम्यधिपत्येनामासि बृहतीदित्तस्यास्ते बृहस्पतिरधिपतिस्वित्रो रक्षितायश्चाधिपतिर्यश्च गोप्ताताभ्यां नमस्तौ नो मृडयतां तेयं भीष्मो यश्च नोद्वेष्टितं वाञ्जं मे ददामि वशिनीनामासीयं दित्तस्यास्ते यमोऽधिपतिः कर्माशग्रीवो रक्षितायश्चाधिपतिर्यश्च गोप्ताताभ्यां नमस्तौ नो मृडयतां तेयं भीष्मो यश्च नोद्वेष्टितं वाञ्जं मे ददामि
एतयो नामस्ततेषाम् वःपुरो ग्रह अग्निर्व इषवः सनिलो वातनामम् तेभ्यो वो नमस्ते नो मृडयत तेयम् विष्णो यच्च नो द्वेष्टिदम् भोजम् वेददामि निलिम्पनामस्ततेषाम् वो दक्षिणाग्रहा पितरो व इषवः सगरो वातनामम् तेभ्यो वो नमस्ते नो मृडयत तेयम् विष्णो यच्च नो द्वेष्टिदम् भोजम् वेददामि वज्रिणो नामस्ततेषाम् पश्चाद्ग्रहा स्वप्नो व इषवो गह्वरो वातनामम् तेभ्यो वो नमस्ते नो मृडयत तेयम् विष्णो यच्च नो द्वेष्टिदम् भोजम् वेददाम्यमस्तावानो नामस्ततेषाम् व उत्तराद्ग्रह आपो व इषवः समुद्रो वातनामम् तेभ्यो वो नमस्ते नो मृडयत तेयम् विष्णो यच्च नो द्वेष्टिदम् भोजम् वेददाम्यधिपतयो नामस्ततेषाम् व उपरि ग्रहा वर्षम् व इषवो वस्मान् वातनामम् तेभ्यो वो नमस्ते नो मृडयत तेयम् विष्णो यच्च नो द्वेष्टिदम् भोजम् वेददामि क्रव्यानामस्तपार्थिवास्तेषाम् व इह ग्रहा अन्ना व इषवो निपिशो वातनामम् तेभ्यो वो नमस्ते नो मृडयत तेयम् विष्णो यच्च नो द्वेष्टिदम् भोजम् वेददामि शतायुधाय शतवीर्याय शतोतये भीमातिशाहे शतं यो नः शरदो अजितानिन्द्रो ने शतति दुरितानि विश्वा ये चत्वारः पतयो देवयाना अन्तरात्या वा पृथिवी भियन्ति तेषां यो अज्जानिमजीति भावः तस्मै नो देवाः परिदत्तेह सर्वे ग्रीष्मो हेमन्त उत नो वसन्तः शरद्वर्षान् सुमितन्नो अस्तु तेषामृतो नागुं शतशारदानां निभात एषामभये स्याम इदुवत्सराय परिवत्सराय संवत्सराय कृणुता बृहन्नमः तेषां वयगुं सुमतो यज्ञियानां योगचीता आहता स्याम भद्रान्न श्रेयः समनैष्टदेवास्त्वया वसेन समशीमहित्वा स नामयो भोक्पितो आविशस्वशतो गायतनुवेस्यो नः भूतं भव्यं भविष्यद्वशत्स्वाहा नमनुक्सामयदुर्वशत्स्वाहा नमो गायत्री त्रिष्टुब्जगती वशत्स्वाहा नमः पृथिव्यन्तरिक्षं द्योर्वशत्स्वाहा नमोऽग्निर्वायुः सूर्यो वशत्स्वाहा नमः प्राणो व्यानो पानो वशत्स्वाहा नमोऽग्निर्वृष्टिर्वशत्स्वाहा नमः पिता पुत्रः पौत्रो वशत्स्वाहा नमो भूर्भुवस्सुवर्वशत्स्वाहा नमः इन्द्रो दधीचो अस्तभिः वृत्राण्यप्रतिष्कृतः जघाननवतीर्नव यच्छन्नश्वस्य यच्छिरः पर्वतेष्वपश्रितम् तद्विदच्छर्यणावति अत्राह घोरमन्वत नाम त्वष्टुरपीच्यम् इत्था चन्द्रमसो गृहे इन्द्रविद्घातिनो बृहत इन्द्रभर्गेभिरर्किणः इन्द्रं वाणीरनोषत इन्द्रयिद्धर्योः सदा सम्मिश्र आवतो युजा इन्द्रो वज्रे हिरण्ययः इन्द्रो दीर्घाय चक्षसे आसूर्यकुं रोहयद्दिवि
विगोभिरत्रिमैरयत इन्द्रवादेषु नो अव सहस्रप्रधनेषु च उग्राभिरूतिभिः तमिन्द्रं वाजयामसि महे भृत्राय हन्तवे सवृषा वृषभो भुवत इन्द्रः सदा मने कृतः ओदिष्टः सबले हितः द्युम्नी श्लोकी सौम्यः गिरावध्यो न संभृतः सबलो अनवच्युतः वाक्षुरुग्रो अस्त्रुतः चक्षुषो हेते मनसो हेते वाचो हेते ब्रह्मणो हेते यो माघायुरभिधासति तमग्ने भेन्याभेनिं कृणु यो भाचक्षुषा यो मनसा यो वाचा ब्रह्मणा घायुरभिधासति तयाग्ने त्वं भेन्या अमुमभेनिं कृणु यत्किञ्चासो मनसा यच्च वाचा यज्ञेर्जुहोति यजुषा हविर्भिः तन्मृत्युर्निर्वृत्या संविधानः पुरादित्तादाहुतीरस्य हन्तु यातु दानानिर्रतिराधुरक्षः ते अस्य घ्नन्तरतेन सत्यम् इन्द्रेषिता आज्यमस्य मत्नन्तु मानत्समृद्धि यदसो करोति हन्वितेऽहं कृतगुं हविः यो मे घोरपचीकृतः अपां चौद उभौ बाहू अपरह्याम्यास्यम् अपरह्यामि ते बाहू अपरह्याम्यास्यम् अग्नेर्देवस्य ब्रह्मणा सर्वं देवदिशं कृतम् पुरामुष्यवषट्कारात् यज्ञं देवेषु नस्कृति शिष्टभस्माकं भूयात् मास्मां प्रापन्नरातयः अन्तिदूरे सतो अग्ने भ्रातृव्यस्याभिदासतः वषट्कारेण वज्रेण कृत्यागं हन्मिकृतामहम् यो भारतं दिवासायं भ्रातश्चान्नो विपीयति अध्यातमिन्द्रवज्रेण भ्रातृव्यं पादयामसि प्राणो रक्षति विश्वमेजत इर्यो भूत्वा बहुधा बहूनि स इत्सर्वं व्यानशे यो देवो देवेषु विभूरन्तः आवृधूता क्षेत्रियद्वगद्वृषाः तरिप्राणं मनसोपशिक्षत अग्रं देवानामिदमत्तु नो हविः मनसश्चित्तेदं भूतं भव्यं च गुप्यते तद्धि देवेष्वग्रियम् आनयेतु पुनश्चरम् सह देवैरिमगुं हवम् मनश्रेयसि श्रेयसि कर्मण्यज्ञपतिं ददत जुषतामेवागिदगुं हविः विराट् देवी पुरोहिता हव्यवाडनपायिनी यया रूपाणि बहुधा वदन्ति पेशागुंसि देवाः परमे जनित्रे सा नो विराडनपस्फुरन्ति वाग्देवी जुषतामिदगुं हविः चक्षुर्देवानां ज्योतिरमृतेऽन्यक्तम् अस्य विज्ञानाय बहुधा निधीयते तस्य सुम्नमशीमहि मानो हासीत् विचक्षणम्
आयुरिन्द प्रतीर्यताम् अनन्धाश्चक्षुषा वयम् जीवा ज्योतिरजीमहि सुभज्योतिरुतामृतम् श्रोत्रेण भद्रभुत शृण्वन्ति सत्यम् श्रोत्रेण वाचं बहुदोद्यमानाम् श्रोत्रेण मोदश्च महश्च श्रूयते श्रोत्रेण सर्वादिश आशृणोमि येन प्राच्य उत दक्षिणा चेदिशः शृण्वत्युत्तरात् कविश्रोत्रम् बहुदोद्यमानम् अरान्नमे विपरिसर्वम् बभूव सिगुम्भे व्याघ्र उतया पृदाकौ त्विशिरग्नौ ब्राह्मणे सूर्येया इन्द्रम् या देवी सुभगा जजान सा न आघन्वर्चसा संविधाना या राजन्ये दुन्दुभावायतायाम् अश्वस्य क्रन्धे पुरुषस्य वायौ इन्द्रम् या देवी सुभगा जजान सा न आघन्वर्चसा संविधाना या हस्तिनि द्वीपिनि या हिरण्ये त्रिशिरश्वेषु पुरुषेषु गोषु इन्द्रम् या देवी सुभगा जजान सा न आघन्वर्चसा संविधाना रथे अक्षेषु वृषभस्य वाजे वाते पर्जन्ये वरुणस्य सुष्मे इन्द्रम् या देवी सुभगा जजान सा न आघन्वर्चसा संविधाना राडसि विराडसि सम्राडसि स्वराडसि इन्द्राय त्वा तेजस्वते तेजस्वन्तः श्रीणामि इन्द्राय त्वोजस्वतमोजस्वन्तः श्रीणामि इन्द्राय त्वा पयस्वते पयस्वन्तः श्रीणामि इन्द्राय त्वायुष्मद आयुष्मन्तः श्रीणामि तेजोसि तत्ते प्रयच्छामि तेजस्वदस्त्वमे मुखम् तेजस्वच्छिरो अस्तु मे तेजस्वात् विश्वतः प्रत्यम् तेजसा सम्पिबद्धिमा ओजोसि तत्ते प्रयच्छामि ओजस्वदस्त्वमे मुखम् ओजस्वच्छिरो अस्तु मे ओजस्वान् विश्वतः प्रत्यम् ओजसा सम्पिबद्धिमा पयोसि तत्ते प्रयच्छामि पयस्वदस्त्वमे मुखम् पयस्वच्छिरो अस्तु मे पयस्वात् विश्वतः प्रत्यम् पयसा सम्पिबद्धिमा आयुरसि तत्ते प्रयच्छामि आयुष्मदस्त्वमे मुखम् आयुष्मच्छिरो अस्तु मे आयुष्मान् विश्वतः प्रत्यम् आयुषा सम्पिबद्धिमा इममग्न आयुषे वर्चसे कृधि प्रियगम् रेतो वरुणसोमराजन् मा देवास्मा अदिते शर्म यच्छ विश्वे देवा जनदष्टिर्यथा सत आयुरसि विश्वायुरसि सर्वायुरसि सर्ववायुरसि यतो वातो मनोजवाः यथा क्षरन्ति सिन्धवः तासाम् वा सर्वासागम् ऋचा अभिषिञ्चामि वर्चसा समुद्र इवासि गम्भना
सोम इवास्य दाभ्यः अग्निरिव विश्वतः प्रत्यङ् सूर्य इव ज्योतिषा विभूः अपान्योद्रवणेरसः तमहमस्मामुष्यायणाय तेजसे ब्रह्मवर्चसाय गृह्णामि अपाम्य ऊर्वौरसः तमहमस्मामुष्यायणाय ओजसे वीर्याय गृह्णामि अपाम्यो मध्यतोरसः तमहमस्मामुष्यायणाय पुष्ट्यै प्रजननाय गृह्णामि अपाम्यो यज्ञयोरसः तमहमस्मामुष्यायणाय आयुषे दीर्घायुत्वाय गृह्णामि आमस्मि प्रथमजानुतस्य पूर्वं देवेभ्यो अमृतस्य नाभिः यो ददाति स इदेवमावाः अहमन्नमन्नमदन्तमस्मि पूर्वभक्तेरभिदहत्यन्नम् यत्तोहासाते अहमुत्तरेषु यात्तमस्य पचमः सुजम्भम् पश्यन्ति धीरा प्रचरन्ति पाकाः जहाम्यन्यं न जहाम्यन्यम् अहमन्नं वशमिच्छरामि समानमर्थं पर्येति भुञ्जत को मामन्नं मनुष्योदयेत परागे अन्नं निहितं लोक एतत् विश्वे देवै पितृभिर्गुप्तमन्नम् यदद्यते लुप्यते यत्परोप्यते शततमीसातनोर्मे बभूव महान्तो चलो सकृद्दुग्धेन पप्रौ दिवं च वृष्टिपृथिवीं च साकम् तत्सम्पिबन्तो न मिनन्ति वेदसः नैतद्भूयो भवति लोकनीयः अन्नं प्राणमन्नमपानबाहुः अन्नं मृत्युं तमुजीवातबाहुः अन्नं ब्रह्माणो जलसंवदन्ति अन्नमाहुः प्रजननं प्रजानाम् मोघमन्नं विन्दते अप्रजेताः सत्यं ब्रमे विपदयित्सतस्य नार्यमणं पुष्यति नो सखायम् केवलागो भवति केवलादि अहं मेघस्तनयन्वर्षन्नस्मि मा वदन्त्यहमध्न्यान् अहं सदमृतो भवामि मदादित्या अधि सर्वे तपन्ति देवीं वाचमजनयन्त देवाः तां विश्वरूपा पशवो वदन्ति सा न मन्द्रेशमोर्जं दुहाना धेनुर्वाघस्मानुपसुष्ठुरेतु यद्वाग्वदन्त्य विचेतनानि राष्ट्री देवानां निशसादमन्द्रान् चतस्र ऊर्जं दुदुहे पयाकुंसि क्वस्मिदस्या परमं जगाम अनन्तामन्तादधिनिर्मितां महीम् यस्यां देवा अदधुर्भोजनानि एकाक्षरा द्विपदागुं षट्पदाञ्च वाचा देवा उपजीवन्ति विश्वे वाचं देवा उपजीवन्ति विश्वे वाचं गन्धर्वा पशवो मनुष्याः वाचीमा विश्वामुपधान्यर्पिता सा नो हवं जुषतामिन्द्रपत्नी वागक्षरं प्रथमजामृतस्य वेदानां मातामृतस्य नाभिः
सानो जुषाणोपयज्ञमागात् अवन्ती देवी सुहवामे अस्तु या ऋषयो मन्त्रकृतो मनीषिणः अन्वेच्छन् देवास्तपसा श्रमेण तां देवीं वाचकं हविषा यजामहे सा नो ददातु सुकृतस्य लोके चत्वारि वाक्परिमिता पदानि तानि विदुर्ब्राह्मणा ये मनीषिणः गुहात्रीणि निहितानेऽङ्गयन्ति तुरीयं वाचो मनुष्या वदन्ति श्रद्धयाग्निः सविध्यते श्रद्धया विन्दते हविः श्रद्धां मगस्य मूर्धनि वरसा वेदयामसि प्रियग्श्रद्धे ददतः प्रियग्श्रद्धे दिदासतः प्रियं भोजेषु यज्वसु इदं उदितं कृधि यथा देवा असुरेषु श्रद्धा मुक्तेषु चक्रिरे एवं भोजेषु यज्वसु अस्माकमुदितं कृधि श्रद्धां देवा यजमानाः वायुगोपा उपासते श्रद्धागं हृदयया कूत्य श्रद्धया हूयते हविः श्रद्धां भ्रातरहवामहे श्रद्धा मध्यं दिनं परि श्रद्धागं सूर्यस्य निमृचि श्रद्धे श्रद्धापये हवा श्रद्धा देवानधिपस्ते श्रद्धा विश्वमिदं जगत् श्रद्धां कामस्य मातरम् हविषा वर्धयामसि ब्रह्मजज्ञानं प्रथमं पुरस्तात् विसेमतः स्वरुचो वेन आवः स बुद्धिया उपमा अस्य विष्टाः सतश्च यो निवसतश्च विवः पिता विराजा वृषभो रथीनाम् अन्तरिक्षं विश्वरूप आविवेश तमैकैरभ्यर्चन्ति वत्सम् ब्रह्मसन्तं ब्रह्मणा वर्धयन्तः ब्रह्मदेवानजनयत ब्रह्म विश्वमिदं जगत् ब्रह्मणः क्षत्रं निर्मितं ब्रह्म ब्राह्मणात्मनः अन्तरस्मिन् दिवे लोकाः अन्तर्विश्वमिदं जगत् ब्रह्मैव भूतानां ज्येष्ठम् तेन कोऽर्हति स्पर्धितुम् ब्रह्मन् देवास्त्रयस्त्रिपुंशत् ब्रह्मन्निन्द्रं प्रजापति ब्रह्मन् हविश्वा भूतानि नावीभान्तः समाहिता चतस्र आशा प्रचरन्त्वग्नयः इमं नो यज्ञं नयतु प्रजानन् घृतं पिन्वन्नजरगुं सुवीरम् ब्रह्म समिद्भवत्याहुतीनाम् आगावो अक्मन्नुतभद्रमक्रन् सीदन्तु गोष्ठे रणयन्त्वस्मे प्रजापती पुरुरूपा इह स्युः इन्द्राय पूर्वे ऋषसो दुहानाः इन्द्रो यद्वने प्रणते च शिक्षति उपेत्तदाति न स्वं मुषायति भूयो भूयो रयिमिदस्य वर्धयन् अभिन्ने खिल्ले निददाति देवयुम् ददानशन्ति न दभाति तस्करः नैना अमित्रोऽतिराददर्शति देवागश्च याभिर्यजते ददाति च जोगित्ताभिः सचते गोपतिः सह नदा अर्वारेणुककाटो अश्नुते न सर्गस्ततत्रमुपयन्ति ता अभि उरुगाय अभयं तस्य ता अनु
गावो मर्त्यस्य विचरन्ति यज्वनः गावो भगो गाव इन्द्रो मे अच्छात् गावः सोमस्य प्रथमस्य भक्षः इमाया गावः सजना स इन्द्रः इच्छामि धृता मनसा चिदिन्द्रम् योऽयं गावो मेदयता कृशंश्चित् अश्लीलं चित्कृणुत सुप्रतीकम् भद्रं ग्रहं कृणुत भद्रवाचः बृहद्वो वय उच्यते सभासु प्रजापते सोऽयवसगं हृषन्तीः शुद्धा अपस्वप्रभाणे पिबन्तीः भावस्तेन ईशतमागशपुंसः परिवोहीति रुद्रस्य वृञ्जात् उपेतमुपपर्चनम् आसुगोषूपपृच्छताम् उपदशमस्य रेतसि उपेन्द्रतमवीर्ये तासूर्या चन्द्रमसा विश्वभृत्तमा महत तेजो वसुमद्राजतो दिवि सामात्मानाचलतः सामचारिणा ययोर्व्रतं न भवेदातु देवयोः उभावन्तो परियात अन्याः दिवो न रश्मिगस्तनुतोऽव्यर्णवे उभा भुवन्ति भुवना कविक्रतु सूर्यानचन्द्राचलतो हतामति पदेद्यवद्विश्वविदा उभा दिवः सूर्या उभा चन्द्रमसा विचक्षणा विश्ववारावरिभोभावरेण्य तानो मतं मणिमन्तामयव्रता विश्ववपरि प्रकरणातरन्ता स्ववर्विदा दृशये भूरिरश्मि सूर्या हि चन्द्रावसुत्वेषदर्शता मनस्विनो भानुचरतोऽनुसंविवम् अस्य श्रवो नद्यः सप्त बिभ्रति द्याभाक्षामा पृथिवीदर्शदम् वपुः अस्मे सूर्या चन्द्रमसा विचक्षे श्रद्धेकमिन्द्रजलतो विचत्पुरम् पूर्वापरं चलतो भाजयेतौ शिशो क्रीडन्तो परियातो अध्वरम् विश्वान्यो भुवनाभिचष्टे ऋतो नन्यो विदधज्जायते पुनः हिरण्यवर्णाश्रुजयः पावकायासु जातः कश्यपो यास्विन्द्रः अग्न्या गर्भं दधिरे विरूपास्तान आपश्यग्रस्यो न भवन्तु या सागं राजा वरुणो याति मध्ये सत्यानते अपपश्यञ्जनानाम् मधुश्चुधश्चुचयो या पावकास्तान आपश्यग्रस्यो न भवन्तु यासां देवादिविकृण्वाति भक्ष्या अन्तरिक्षे बहुधा भवन्ति या पृथिवीं पयसोदन्ति शुक्रास्तान आपश्यग्रस्यो न भवन्तु शिवेन भाजक्षुषा पश्यतापश्शिवया तनवोपस्पृशतत्वचं मे सर्वागम् अग्नेकं रत्सुषतो हुवे भोमयि मर्चो बलमोधो निधत्त आपो भद्रा घृतविदाप आसुरग्नि सोमो बिभ्रत्यापयित्ताः तीव्रो न सोमसुप्रजामरङ्गम आभा प्राणेन सह वर्चसागन् आदिपश्याभृतवाषढोऽम्याभागोषो गच्छति वाङ्म आसाम् मन्ये भेदानो अमृतस्य तर्हि हिरण्यवर्णा अतृपं यदावः न सदासीन्नो सदासीत् तदानीम् नासीद्रजो नो व्योमा परो यत् किमापरीभक्कुहकस्य शर्मन् अम्भः किमासीत् गहनं गभीरम् न भृत्युरमृतं तर्हि न
रात्रिया अह्न आसीत् प्रकेतः आनीदवातग्रस्वदया तदेकम् तस्माद्धान्यं न परः किञ्चनास तव आसीत् तमसा गूढमग्रे प्रकेतम् सलिलकं सर्वमा इदम् तुच्छेदाभ्यभिहितं यदासीत् तपसस्तन्महिना जायतैकम् कामस्तदग्रे समवर्तताधि मनसोरेतप्रथमं यदासीत् सतो बन्ध्वमसति निरविन्दन् हृदि प्रदेश्य कवयो मनीषा तिरश्चीनो विततो रश्मिरेषाम् तिरश्चीनो विततो रश्मिरेषाम् अधस्विदासीत् दुपरि स्विदासीत् रेतोधा आसन् महिमान आसन् स्वधा अवस्था प्रयति परस्तात् को अर्धा वेदक इह प्रवोचत कुत आजाता कुत इयं विसृष्टिः अर्वाग्देव अस्य विसर्जनाय अथा को वेदयत आबभूव इयं विसृष्टिर्यत आबभूव यदि वा ददे यदि वा न यो अस्याध्यक्षः परमे व्योमन् सो अङ्गवेद यदि वा न वेद किग्स्विद्वरं कहुसवृक्ष आसीत् यथोत्या वा पृथिवी निष्टचक्षुः मनीषिणो मनसा पृच्छते दुदत यदद्यतिष्ठद्भुवनानि धारयन् अस्य श्रवो नद्यः सप्त बिभ्रति द्यावाक्षमा पृथिवी दर्शतं वपुः अस्मे सूर्या चन्द्रमसाभिचक्षे श्रद्धेकमिन्द्रचरतो विचर्तुरम् पूर्वापरं चरतो वाययैतौ शिशो क्रीडन्तो परिजातो अध्वरम् विश्वान्यन्या भुवनाभिचष्टे ऋतोधन्यो विदधज्जायते पुनः हिरण्यवर्णाश्व चयः पावकायासु जातः कश्यपो यास्विन्द्रः अग्न्या गर्भं दधिरे विरूपास्तान आपश्यग्रस्यो न भवन्तु यासागुं राजा वरुणो याति मध्ये सत्यानृते अवपश्यन् जनानाम् मधुश्चुतश्चु च यो या पावकास्तान आपश्यग्रस्यो न भवन्तु यासां देवादिविकृण्वन्ति भक्षय्या अन्तरिक्षे बहुधा भवन्ति या पृथिवीं पयसोदन्ति शुक्रास्तान आपश्यग्रस्यो न भवन्तु शिवेन वाचक्षुषा पश्यतापश्शिवया तनुवापस्पृशतत्वचं मे सर्वागम् अग्नेगं रप्सुषदो हुवे भोमयिवर्चो बलबोधो निधत्त आपो भद्रा घृतमिलाप आसुरग्निशोभो बिभ्रत्यापयित्ताः तीव्ररसो मधुप्रचामरङ्गम आभा प्राणेन सह वर्चसागन् आदित्पश्याभ्युतवा शृणोद्व्याभागोषो गच्छति वाङ्न आसाम् मन्ये भेदानो अमृतस्य तर्हि हिरण्यवर्णा अतृपं यदावः ब्रह्मवनं ब्रह्मसवृक्ष आसीत् यथोत्या वा पृथिवी निष्टचक्षुः मनीषिणो मनसा विप्रवीविवः ब्रह्माद्यतिष्ठद्भुवनानि धारयन्
प्रातरग्निम् प्रातरिन्द्रगम् हवामहे प्रातर्मित्रा वरुणा प्रातरश्विना प्रातर्भगम् पूषणम् ब्रह्मणस्पतिम् प्रातः सोममुत रुद्रगुम् भुवेम प्रातर्जितम् भगमुग्रगुम् भुवेम वयम् पुत्रमदितेर्यो विधत्ता आद्रश्चित्यम् मन्यमानस्तुरश्चित राजा चित्यम् भगम् भक्षीत्याह भगप्रणेतर्भगसत्यराधः भगेवाद्यमुदभतदन्नः भगप्रणो जनयगोभिरश्वैः भगप्रणभिर्भ्रुवन्तः स्याम उतेदानीम् भगवन्तः स्याम उत प्रभित्व उत मध्ये अन्नाम् उतोदितामगवन् सूर्यस्य वयम् देवानागुम् सुमतो स्याम भग एव भगवागुम् अस्तु देवाः तेन वयम् भगवन्तः स्याम तन्त्वा भग सर्व इज्जो हवीमि स नो भगपुर एता भवेह समध्वरा योषसो नमन्त रविक्रामे वशुचये पदाय पर्वाचीनम् वसुविदम् भगन्नः रथमिवाश्वावाजिन आवहन्तु अश्वावतीर्गोमतीर्न उषासः वीरवतीः सदमुच्छातु भद्राः धृतम् दुहाना विश्वतः प्रपीनाः यूयम् पात स्वस्तिभिः सदा नः अग्निर्नः पातु कृत्तिकाः नक्षत्रम् देवमिन्द्रियम् इदमासाम् विचक्षणम् अभिरासम् जुहोतन यस्य भान्तिरस्मयो यस्य केतवः यस्येमा विश्वा भुवनानि सर्वा स कृत्तिकाभिरभिसंवसानः अग्निर्नो देवः सुविते ददातु प्रजापतिरोहिणी वेतु पत्नी विश्वरूपा बृहती चित्रभानुः सा नो यज्ञस्य सुविते ददातु यथा जीवेम शरदः सवीराः रोहिणी देव्युदगात् पुरस्तात् विश्वारूपाणि प्रतिमोदमाना प्रजापतिगम् हविषा वर्धयन्ति प्रिया देवानामुपयातु यज्ञम् सोमो राजा मृगशीर्षेण आगन्न शिवम् नक्षत्रम् प्रियमस्य धाम आप्यायमानो बहुधा जनेषु रेतः प्रजाम् यजमाने दधातु यद्धे नक्षत्रम् मृगशीर्षमस्ति प्रियगम् राजन् प्रियतमम् प्रियाणाम् तस्मै ते सोम हविषा विधेम शन्न एति द्विपदे चतुष्पदे आर्द्रया रुद्रप्रथमानयेति श्रेष्ठो देवानां पतिरग्नियानाम् नक्षत्रमस्य हविषा विधेम मानप्रजागम्भीरिषन्मोतवीरान् एते रुद्रस्य परिणो वृणत्व आर्द्रा नक्षत्रम् जुषतागम् हविर्नः प्रमुञ्चमानो दुरितानि विश्वा अपादशकम् सन्नुदतामरातिम् पुनर्नो देव्यदिति स्पृणोतु पुनर्वसुधः पुनरेताम् यज्ञम् पुनर्नो देवा अभियन्तु सर्वे पुनः पुनर्वो हविषा यजामः देवानदेव्यदितिरगर्वा
विश्वस्य भर्त्रे जगतः प्रतिष्ठा पुनर्वसो हविषा वर्धयन्ति प्रियं देवानामप्येतुपाथः बृहस्पति प्रथमं जायमानः तिष्यं नक्षत्रमभिसम्बभूव श्रेष्ठो देवानां प्रतनासु जिष्णुः दिशो न सर्वा अभयं न अस्तु तिष्यः पुरस्तादुतमध्यतो नः बृहस्पतिर्नः परिपातु पश्चात् बाधेतां द्वेषो अभयं कृणुताम् सुवीर्यस्य पतयस्याम इदगं सर्पेभ्यो हविरस्तु जुष्टम् आश्रेषा येषामनुयन्ति चेतः ये अन्तरिक्षं पृथिवीं क्षियन्ति तेन सर्पासो हवमागमिष्ठाः ये रोचने सूर्यस्यापि सर्पाः ये दिवं देवीमनुसञ्चरन्ति येषामाश्रेषा अनुयन्ति कामम् तेभ्यः सर्पेभ्यो मधुमज्जोमि उपहूता पितरो ये मघासु मनोजवसः सुकृतः सुकृत्याः तेनो नक्षत्रे हवमागमिष्ठाः स्वदाभिर्यज्ञं प्रयतं जुषन्ताम् ये अग्निदग्धा येनग्निदग्धाः एवं लोकं पितरः क्षीयन्ति यागश्च विद्मयागं कुचन प्रविद्म मघासु यज्ञगं सुकृतं जुषन्ताम् गभां पतिः फल्गुनी नामसि त्वम् तदर्यमन्वरुणमित्रचारु तन्त्वाभयगं सवितारगं सलीनाम् जीवाजीवन्तमुपसंविषेम येनेमा विश्वा भुवनानि सञ्जिता यस्य देवा अनुसंयन्ति चेतः अर्यमा राजा चरस्तु विश्वान् फल्गुनीनामृषभो रवीति श्रेष्ठो देवानां भगवो भगासि तदत्वा विदुः फल्गुनीस्तस्य वित्तात् अस्मभ्यं क्षत्रमजरगं सुवीर्यम् गोमदश्ववदुपसन्नुदेह भगोह दाता भगयित्प्रदाता भगो देवी फल्गुनीराविवेश भगस्येत्तं प्रसवं गमेम यत्र देवैः सदमादं मदेम आयातु देवः सवितोपयातु हिरण्ययेन सुवृता रथेन वहन् अस्तगं सुभगं विद्मनापसम् प्रयच्छन्तं पपुरिं पुण्यमच्च अस्तप्रयच्छत्वमृतं वसीयः दक्षिणेन प्रतिगृह्णीमयेन दातारमद्य सविता विदेय यो नो हस्ताय प्रसुभाति यज्ञम् त्वष्टा नक्षत्रमभ्येति चित्राम् सुभगं ससंयुभतिगं रोचमानान् निवेशयन्नमृतान् मर्त्यागश्च रूपाणि विगुंषद्भुवनानि विश्वा तन्नस्त्वष्टा तदुचित्रा विचष्टाम् तन्नक्षत्रं बोरिता अस्तु मह्यम् तन्न प्रजाभिरवतीगं सरोतु गोभिर्नो अश्वैः समनत्व यज्ञम् वायुर्नक्षत्रमभ्येति निष्ठा तिग्मशृङ्गा वृषभोरोरुवाणः समीरयन् भुवना मातरिश्वा अभर्द्वेषागंसि नुदतामरातेः तन्नो वायुस्तदुनिष्टा शृणोतु
तन्नक्षत्रं भूरिता अस्तु मह्यम् तन्नो देवासो अनुजानन्तु कामम् यथा तरेम दुरितानि विश्वा दूरमस्मच्छत्रवो यन्तु भीताः तदिन्द्राग्ने कृणुतां तद्विशाखे तन्नो देवा अनुमदन्तु यज्ञम् पश्चात् पुरस्तादभयन्नो अस्तु नक्षत्राणामधिपत्ये विशाखे श्रेष्ठाविन्द्राग्ने भुवनस्य गोपौ विशोषश्चत्रो न पबाधमानौ अवाक्षुधं नुदता वरातिम् पूर्णा पश्चादुत पूर्णा पुरस्तात् उन्मध्यतः पौर्णमासीदिकाय तस्यां देवा अधिसंवसन्तः उत्तमेनाक इह वादयन्ताम् पृथ्वी सुवर्चायुवतिः सजोषाः पौर्णमास्युदघाच्छोभमाना आप्याययन्ते दुरितानि विश्वा उरुन्दुहां यजमानाय यज्ञम् रुद्ध्यास्महव्यैर्नमसोपसद्य मित्रं देवं मित्रधेयं नो अस्तु अनुराधान् हविषा वर्धयन्तः शतं जीवेम शरदः सवीराः चित्रं नक्षत्रमुदगात् पुरस्तात् अनुराधास इति यद्वदन्ति तन्मित्र एति पथिभिर्देवयानैः हिरण्ययैर्विदतेरन्तरिक्षे इन्द्रो ज्येष्ठामनुनक्षत्रमेति यस्मिन् वृत्रं वृत्रतोर्ये ततार तस्मिन् वयममृतं दुहानाः क्षुदं तरेम दुरितिं दुरिष्टिम् पुरन्दराय वृषभाय धृष्टभे अषाढाय सहमानाय मीढुषे इन्द्राय ज्येष्ठा मधुमद्वहाना उरं कृणोतु यजमानाय लोकम् मूलं प्रजां वीरवतीं विदेय पराच्चेतु निर्रतिः पराचा गोभिर्नक्षत्रा पशुभिः समर्थम् अहर्भूयाद्यजमानाय मह्यम् अहर्नो अद्य सुविते ददातु मूलं नक्षत्रमिति यद्वदन्ति पराचीं भाचा निर्रतिं ददामि शिवं प्रजाये शिवमस्तु मह्यम् या दिव्या आपयसा सम्बभूवुः या अन्तरिक्ष उत पार्थिवीर्याः या सामशाला अनुयन्ति कामम् तान आपश्यग्गस्यो न भवन्तु याश्च कोऽप्यायाश्च नाद्याः समुद्रियाः याश्च वैशन्ते हृतप्रासचीर्याः या सामशाला मधुभक्षयन्ति तान आपश्यग्गस्यो न भवन्तु तन्नो विश्वे उपशृण्वन्तु देवाः तदशाला अभिसंयन्तु यज्ञम् तन्नक्षत्रं प्रददां पशुभ्यः कृषिर्वृष्टिर्यजमानाय कल्पताम् शुभ्राः कन्यायुवतयः सुपेशसः कर्मकृतः सुकृतो वीर्यावतीः विश्वान् देवान् अभिषा वर्धयन्ति अषाढात् काममुपयान्तु यज्ञम् यस्मिन् ब्रह्माभ्यजयः सर्वमेतत् अमुञ्च लोकमिदमुच सर्वम् तन्नो नक्षत्रमभिजिद्विजित्य श्रियं दधात्वहृणीयमानम्
उभौ लोकौ ब्रह्मणा सञ्जितेमौ तन्नो नक्षत्रमभिजिद्विचष्टा तस्मिन् वयं प्रतनाः सञ्जयेम तन्नो देवासो अनुजानन्तु कामम् शृण्वन्ति श्रोणाममृतस्य गोपा पुण्यामस्य उपशृणोति वाचम् मयीं देवीं विष्णुभक्तिमधूर्याम् प्रतीचीमेनागम् हविषा यजामः त्रेधा विष्णुरुरुगायो विचक्रमे महीं दिवं पृथिवीमन्तरिक्षम् तच्छ्रोणेति श्रव इच्छमाना पुण्यश्लोकं यजमानाय कृण्वति अष्टो देवा वसवः सोऽन्यासः चरस्रो देवी रजराश्रविष्ठाः ते यज्ञं पातु रजसः परस्तात् संवत्सरेण अमृतघ्नः स्वस्ति यज्ञं न पातु वसवः पुरस्तात् दक्षिणतोऽभियन्तु श्रविष्ठाः पुण्यं नक्षत्रमभिसंविशाम माधो अरातिरगस्गुंसागन्न शत्रस्य राजा वरुणोऽधिराजः नक्षत्राणागुं शतभिषक्वसिष्ठः तौ देवेभ्यः कृणुतो दीर्घमायुः शतगुं सहस्रभेषजानि धत्तः यज्ञेनो राजा वरुण उपयातु तन्नो विश्वे अभिसंयन्तु देवाः तन्नो नक्षत्रगुं शतभिषग्जुषाणम् दीर्घमायुः प्रतिरद्भेषजानि अज एकपादुदगात् पुरस्तात् विश्वभूतानि प्रतिबोधमानः तस्य देवा प्रसवं यन्ति सर्वे प्रोष्ठपदासो अमृतस्य गोपाः विभ्राजमानः समिधान उग्रः आन्तरिक्षमरुहत गन्द्यान् तगुं सूर्यं देवमजमेकपादम् प्रोष्ठपदासो अनुयन्ति सर्वे अहिर्बुद्धियः प्रथमानयेति श्रेष्ठो देवानामुतमानुषाणाम् तं ब्राह्मणाः सोमपाः सोम्यासः प्रोष्ठपदासो अभिरक्षन्ति सर्वे चत्वार एकमभिकर्म देवाः प्रोष्ठपदास इति यान् वदन्ति ते बुद्धियं परिषद्यग्रस्त्वन्तः अहिगुं रक्षन्ति नमसोपसद्य पूषा रेवत्यन्वेति पन्थान् पुष्टिपते पशुपा भाजवस्त्यौ इमानि हव्या प्रयताजुषाणा सुगैर्भयादेरुपयातां यज्ञम् क्षुद्रान् पशोर्नक्षतु रेवतीनः गावो न अश्वागुम् अन्वेतु पूषा अन्नगुं रक्षन्तो बहुधा विरूपम् वाजगुं सनुतां यजमानाय यज्ञम् तदश्विनावश्वयुजोपयाताम् शुभं गमिष्ठो सुयमेभिरश्वैः स्वं नक्षत्रगं हविषा यजन्तौ मध्वा सम्पृक्तो यजुषा समक्तौ यौ देवानां विसजो हव्यबाहौ विश्वस्य दूतावमृतस्य गोपौ तौ नक्षत्रं युजुषाणोपयाताम् नमोऽश्विभ्यां नमोऽश्वयुभ्याम् अपपाप्पानं भरणीर्भरन्तु तद्यगो राजा भगवान् विचष्टान्
लोकस्य राजा महतो महान् हि सुरण्डः पन्थामभयम् कृणोतु यस्मिन्नक्षत्रे यम इति राजा यस्मिन्नेनमभ्यषिञ्चन्त देवाः तदस्य चित्रगम् हविषाय दाम अपपाप्मानम् भरणीर्भरन्तु निवेशने सङ्गमने वसूनाम् विश्वारूपाणि वसून्यावेशयन्ति सहस्रपोषकम् सुभगानराणासान आगन्वर्चसा संविधानात् यत्ते देवा अध दुर्भागदे यममावास्ये संवसन्तो महित्वा सा नो यज्ञम् पिबृहि विश्ववारे रयिम् नो देहि सुभगे सुवीरम् नवो नवो भवति जायमानोऽन्नाम् केतुर्षसा वेत्यग्रे भागम् देवेभ्यो विददात्यायन्त चन्द्रमास्तिरति दीर्घमायुः यमादित्यागुंशुमाप्याययन्ति यमक्षितमक्षितयः पिबन्ति तेन नो राजा वरुणो बृहस्पतिराप्याययन्तु भुवनस्य गोपाः ये विरूपे समनसा संव्ययन्ति समानम् तन्तुम् परितातनाते विभो प्रभो अनुभो विश्वतो हुवे तेनो नक्षत्रे हवमागमेदम् वयम् देवी ब्रह्मणा संविधानाः स्वरत्नासो देववीतिम् दधानाः अहोरात्रे हविषा वर्धयन्तः अधिपाप्मानमतिमुक्त्यागमेव प्रत्युपदृश्यायते व्युच्छन्ते दुहिता दिवः अपो मही वृणुते चक्षुषा तभो ज्योतिष्कृणोति सोनरी बुधुश्रियाः स च ते सूर्यः स च बुध्यन्नक्षत्रमर्चिमत तवेदुषोऽव्युषि सूर्यस्य च संभक्तेन गमेमहि तन्नो नक्षत्रमर्चिमत भानुमत्तेज उच्चरत उपयज्ञविहागमत प्रनक्षत्राय देवाय इन्द्रायेन्दुगुम् हवामहे सनः सविता सुवत्सनिम् पुष्टिदाम् वीरवत्तमम् उदुत्यम् जातवेदसम् देवम् वहन्ति केतवः दृशे विश्वाय सूर्यम् चित्रम् देवानामुदघातनीकम् चक्षुर्मित्रस्य वरुणस्याग्नेः आप्रात्या वा पृथिवी अन्तरिक्षगम् सूर्य आत्मा जगतस्तस्तुषश्च अदितिर्णवुरुष्यत्वदितिः शर्म यच्छतु अदितिः पात्वगम् हसः महीमूषु मातरगुम् सुभ्रतानामृतस्य पत्नी पवसे हुवेम तुविक्षत्रामदरन्ति मुरुचीगुम् सुशर्माणमदितिगुम् सुप्रणीतिम् इदम् विष्णुर्विचक्रमे त्रेधा निदते पदम् समूढमस्य पागुम् सुरे प्रतद्विष्णुस्तवते वीर्याय भृगोन भीमक्कुचलो गिरिष्ठाः यस्योरुषु त्रिषु विक्रमणेषु अधिक्षयन्ति भुवनानि विश्वा अग्निर्भूर्धादिवः ककुत्पतिपृथिव्या अयम् अपागुम् प्रेतागुम् सिजिन्वति भुवो यज्ञस्य रजसश्च धेता यत्रानि यद्भिः स च ते शिवाभिः
दिवि मूर्धानं ददिशे सुहर्षां जिह्वामग्ने चकृषे हव्यवाहम् अनुधात्यानुमतिर्यज्ञं देवेषु मन्यताम् अग्निश्च हव्यवाहनो भवतां दाशु सेमयः अन्विदनुमते त्वं मन्यासे सञ्चनकृति कर्त्वे दक्षायनो इह प्रणआयो पुंसितारिषः अव्यवाहमभिमातिशाहम् रक्षोहनं प्रतनासु जिष्णुम् ज्योतिष्मन्तं दीत्यतं पुरन्धिम् अग्निग्रस्विष्टकृतमाहुवेम स्विष्टमग्ने अभितत्पृणाहि विश्वादेव प्रतना अभिष्य पुरुं न पन्थां प्रदिशन् विभाहि ज्योतिष्मध्ये ह्यजरन्न आयुः अग्नये स्वाहा कृत्तिकाभ्यः स्वाहा अम्बाले स्वाहा तुलाले स्वाहा नितल्ले स्वाहा भ्रयन्ते स्वाहा मेघयन्ते स्वाहा वर्षयन्ते स्वाहा चुगुणिकाले स्वाहा प्रजापतये स्वाहा रोहिण्ये स्वाहा रोचमानायै स्वाहा प्रजाभ्यः स्वाहा सोमाय स्वाहा मृगशीर्षाय स्वाहा इन्वकाभ्यः स्वाहोषधीभ्यः स्वाहा राज्याय स्वाहा विजित्यै स्वाहा रुद्राय स्वाहात्रायै स्वाहा पिन्वमानायै स्वाहा पशुभ्यः स्वाहा आदित्यै स्वाहा पुनर्वसुभ्याम् स्वाहा भूत्यै स्वाहा प्रजात्यै स्वाहा बृहस्पतये स्वाहा तिष्याय स्वाहा ब्रह्मवर्चसाय स्वाहा सर्पेभ्यः स्वाहा श्रेषाभ्यः स्वाहा दन्तशूकेभ्यः स्वाहा पितृभ्यः स्वाहा मघाभ्यः स्वाहा नगाभ्यः स्वाहा गदाभ्यः स्वाहा रुन्धतीभ्यः स्वाहा हर्यम्णे स्वाहा फल्गुनेभ्यः स्वाहा पशुभ्यः स्वाहा भगाय स्वाहा फल्गुनेभ्यः स्वाहा श्रेष्ठ्याय स्वाहा सवित्रे स्वाहा हस्ताय स्वाहा ददते स्वाहा पृणते स्वाहा प्रयच्छते स्वाहा प्रतिगृह्णते स्वाहा त्वष्टे स्वाहा चित्रायै स्वाहा चैत्राय स्वाहा प्रजायै स्वाहा वायवे स्वाहा नित्यायै स्वाहा कामचाराय स्वाहा विजित्यै स्वाहा इन्द्राग्निभ्यः स्वाहा विशाखाभ्यः स्वाहा श्रेष्ठ्याय स्वाहा विजित्यै स्वाहा पौर्णमास्यै स्वाहा कामाय स्वाहा गत्यै स्वाहा मित्राय स्वाहा मूढादेभ्यः स्वाहा मित्रधेयाय स्वाहा विजित्यै स्वाहा इन्द्राय स्वाहा ज्येष्ठायै स्वाहा
अध्यैश्चाय स्वाहा विजित्यै स्वाहा प्रजापतये स्वाहा मूलाय स्वाहा प्रजायै स्वाहा अभ्यः स्वाहा षाडाभ्यः स्वाहा समुद्राय स्वाहा कामाय स्वाहा अभिजित्यै स्वाहा विश्वेभ्यो देवेभ्यः स्वाहा षाडाभ्यः स्वाहा अनपजय्याय स्वाहादित्यै स्वाहा ब्रह्मणे स्वाहा भिजते स्वाहा ब्रह्मलोकाय स्वाहा विजित्यै स्वाहा विष्णवे स्वाहा श्रोणायै स्वाहा श्लोकाय स्वाहा श्रुताय स्वाहा वसुभ्यः स्वाहा श्रविष्ठाभ्यः स्वाहा अग्राय स्वाहा परेत्यै स्वाहा वरुणाय स्वाहा शतभिषजे स्वाहा भेषजेभ्यः स्वाहा अजायैकपदे स्वाहा प्रोष्ठपदेभ्यः स्वाहा तेजसे स्वाहा ब्रह्मवर्चसाय स्वाहा अहये बुद्धियाय स्वाहा प्रोष्ठपदेभ्यः स्वाहा प्रतिष्ठायै स्वाहा ओष्णे स्वाहा रेवत्यै स्वाहा पशुभ्यः स्वाहा अश्विभ्यः स्वाहा अश्वयुभ्यः स्वाहा श्रोत्राय स्वाहा श्रुत्यै स्वाहा यमाय स्वाहा अपरणेभ्यः स्वाहा राज्याय स्वाहा विजित्यै स्वाहा अमावास्यायै स्वाहा कामाय स्वाहा गत्यै स्वाहा चन्द्रमसे स्वाहा प्रतिदृश्यायै स्वाहा अहोरात्रेभ्यः स्वाहा अर्धमासेभ्यः स्वाहा मासेभ्यः स्वाहा ऋतुभ्यः स्वाहा संवत्सराय स्वाहा अन्धे स्वाहा रात्रिये स्वाहा अतिमुक्त्यै स्वाहा उषसे स्वाहा व्युष्टे स्वाहा व्योषस्यै स्वाहा व्युच्यन्ते स्वाहा विष्ट्यायै स्वाहा नक्षत्राय स्वाहोदेश्यते स्वाहा उद्यते स्वाहोदिताय स्वाहा हरसे स्वाहा भरसे स्वाहा भ्राजसे स्वाहा तेजसे स्वाहा तपसे स्वाहा ब्रह्मवर्चसाय स्वाहा सूर्याय स्वाहा नक्षत्रेभ्यः स्वाहा प्रतिष्ठायै स्वाहा अदित्यै स्वाहा प्रतिष्ठायै स्वाहा विष्णवे स्वाहा यज्ञाय स्वाहा प्रतिष्ठायै स्वाहा दधिक्राव्यो अकालिशं धिष्टोरश्वस्य भाजिनः सुरभिरो मुखाकर प्रणआयोगं शितारिषत आपोयिष्टामयो भुवस्तान ऊर्जे दधातन महेरणाय चक्षसे यावः शिवतमोरसस्तस्य भाजयते हनः
उशतीरिव मातरः तस्मा अरङ्गमामभो यस्य क्षयाय चिन्वथ आपो जनयथाचनः उदुत्तमं वरुणपाशमस्मदवाधमं विमध्यमग्गशथाय अथाभयमादित्यौ व्रते तवानागसो अदितये स्याम अस्तभ्रात्या वृषभो अन्तरिक्षमविनीतपरिमाणं पृथिव्या आसीदद्विश्वा भुवनानि सम्राट् विश्वेत्तानि वरुणस्य व्रतानि यत्किञ्चेदं वरुणदेव्ये जनेभिद्रोऽहं मनुष्याश्चरामसि अचित्तेयत्तवधर्वायुयोऽपि ममानस्तस्मादेन सो देवरीरिषः हितवासो यद्रिविपूर्णदिवि यद्वागा सत्यमुतयन्न विद्म सर्वाता विश्यशितिरेव देवता ते स्याम वरुणप्रियासः अवधेहेणो वरुण नमोभिरवयज्ञेभिरेमहे हविर्भिः क्षयनस्मभ्यमसुरप्रचेतो राजन्नेनाकुंसिशिष्यदकृतानि तत्त्वायाभिब्रह्मणा वन्दमानस्तदाशास्ते यजमानो हविर्भिः अहेडमानो वरुणेह भोज्जनुषगं समान आयुप्रकोशीः हिरण्यवर्णाः शुचयः पावकायासु जातः कश्यपो यास्विन्द्रः अग्न्या गर्भं दधिरे विरूपास्तान आपश्यकस्यो न भवन्तु या राजा वरुणो याति मध्ये सत्यानृते अवपश्यञ्जनानाम् मधुश्रुतश्रुचयो या पावकास्तान आपश्यकस्यो न भवन्तु यासां देवादिवि कृण्वन्ति भक्ष्यं या अन्तरिक्षे बहुधा भवन्ति या पृथिवीं पयसोदन्ति शुक्रास्तान आपश्यकस्यो न भवन्तु शिवेन वाचक्षुषा पश्यता पश्शिवया तनुवोपस्पृशतत्वचं मे सर्वागम् अग्नेगं रप्सुषतो हुवे गोपरिवच्चो बलमोजो निधत्त यदः सम्प्रयतीरः वनदताहते तस्मादाहत्यो नामस्तथा वो नामानि सिन्धवः यत्प्रेषिता वरुणेन ताश्रीपकं समवल्गत तदाप्नोदिन्द्रो वो यतीस्तस्मादापो अनुस्तन अवकामग्गस्यन्दमाना अवीवरत भोहिकम् इन्द्रो वश्यक्तिभिर्देवीस्तस्माद्वार्णामवोहिकम् एको देव अप्यतिष्ठस्यन्दमाना यथा वशम् उदानिशुर्महीरिति तस्मादुदकमुच्यते आपो भद्रा हृतमिदाप आसुरग्ने सोमोऽभिभ्रत्या बलित्ताः तीव्ररसो मधुपृचामरङ्गम आमा प्राणेन सह वर्चसा गन्न आदित्पश्याम्यतवाशुढोम्यामाकोशो गच्छति वाङ्म आसाम् मन्ये भेजानो अमृतस्य तर्हि हिरण्यवर्णा अतृपं यदावः आपो यिष्ठामयो भुवस्तान ऊर्जे ददातन महेरणाय चक्षसे यो वः शिवतमोरसस्तस्य भाजयते हनः उशतीरिव मातरः तस्मा अरङ्गमामभो यस्य क्षयाय चिन्वथ आपो जनयथाचनः दिवि श्रयस्वान्तरिक्षे यतस्व पृथिव्या सम्भव ब्रह्मवर्चसमसि ब्रह्मवर्चसायत्वात् पवमानः स्ववर्जनः पवित्रेण विचर्षणिः यः पोता स पुनातु मा
पुनन्तु मा देवजनाः पुनन्तु मनवो धिया पुनन्तु विश्व आयवः जातवेदः पवित्रवद पवित्रेण पुनाहिमा शुक्रेण देवदीत्यत अग्ने क्रत्वा क्रतुगुम्रनु यत्ते पवित्रवर्चिषि अग्ने विततमन्तरा ब्रह्मतेन पुनीमहे उभाभ्यादेव सवितः पवित्रेण समेन च इदं ब्रह्म पुनीमहे वैश्वदेवी पुनते देव्याघात यस्यै बह्वीस्तनवो वीतपृष्ठाः तया मतन्तः सदमात्येषु वयग्गस्याः पतयोरयीणाम् वैश्वानरो रश्मिभिर्मा पुनातु वातप्राणेने शिरोमयो भूः द्यावा पृथिवी पयसा पयोभिः ऋतावरे यज्ञये मा पुनीता बृहद्भिः सवितस्त्रुभिः वरजिष्ठैर्देवमन्मभिः अग्ने दक्षैः पुनाहिमा येन देवा अपुनत येनापो दिव्यङ्कषः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे यः पावभानेरद्धेति ऋषिभिः सम्रघुम्रसम् सर्वगं सपूतमश्नाति स्वदिदं मातरिश्वना पावभानेर्यो अद्धेति ऋषिभिः सम्रघुम्रसम् तस्मै सरस्वती दुहे क्षीरकं सर्पिर्मधूदकम् आवमाने स्वस्त्ययनेः सुदुघाहि पयस्वतीः ऋषिभिः संवृतो रसः ब्राह्मणे स्वमृतकं हितम् पावमानेर्दिशन्तु नः इमं लोकमथो अमुम् कामान् समर्थयन्तु नः देवैः समाभृताः आवमाने स्वस्त्ययनेः सुदुघाहि घृतश्च्युतः ऋषिभिः संवृतो रसः ब्राह्मणे स्वमृतकं हितम् तेन देवा पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावभान्यः पुनन्तु माम् राजापत्यं पवित्रम् शतोत्यामगं हिरण्मयम् तेन ब्रह्मविदो वयम् पूतं ब्रह्म पुनीमहे इन्द्रः सुनीति सह वा पुनातु सोमस्वस्त्या वरुणः समीक्षा यमो राजा प्रवृणाभिः पुनातु मा जातवेदा मोर्जयन्त्या पुनातु ॐ भूर्भुवः सुवः तच्छय्योरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जि गातु भेषजम् षण्णो अस्तु द्विपदे षञ्चतुष्पदे ॐ शान्तिः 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 हरिः ॐ